विमः यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतं ते दुराचमनीयम् चंदनानुलेपनं यथा विदितोपचारैः शामाग्र्याशं पूजयामि श्रीखण्डं चन्दनदिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम् आधारशक्तये नमः गणेशसंहिताभ्यां नमः वरुणदेवताभ्यो नमः सप्तकृतमातृकेभ्यो नमः षोडशमातृकेभ्यो नमः एतत्कर्म प्रधानदेवताभ्यो नमः स्वागन्धर्वा अखनस्वामिन्द्रस्वा बृहस्पति वामोषधे सोमो राजा विद्वानेकादमुच्यत अक्षताता सुरश्रेष्ठा कुङ्कुमाक्ता सुशोभिता मया निवेदिता भक्त्या ग्रहाणः परमेश्वर माल्यादि सुगन्धेनि मालित्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम् पाण्डात् परो रन्ति पर्फस्परि एवानो दूर्वे ततनु सहस्रेण शतेन च मङ्गलमूर्तये गणपतये नमः दूर्वान् समर्पयामि सिन्दूरानुहरणं सिन्दूरं शोभनं रक्तं सौभाग्यं शुभवरधनं शोभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् सिन्दूरानुहरणं समर्पयामि सौभाग्यदायिन्यै नमः मङ्गलमूर्तये नमः आवाहिदेवेभ्यो नमः देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दुःखो देहि सुगन्धिद्रव्यम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् सुगन्धिद्रव्यं समर्पयामि मङ्गलमूर्तये गणपतये नमः आधारशक्तये नमः सौभाग्यदायिन्यै नमः अपापतये वरुणाय नमः षोडशमातृकेभ्यो नमः षट्कृतमातृकेभ्यो नमः